मोचक मंगल स्त्रोत। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकर्म विरोधकः लोहितो लोहिताक्षश्च सामगानं कृपाकरः धरात्मा जः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसम्प्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्य ते पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्माशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्रामृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराधर भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभि द्वादशभिः श्लोकैः स्तोति च धरासुतं महत्तीं श्रियमाप्नोति हापरोधन्दो युवा। इति श्रीऋणमोचकः मङ्गलस्तोत्रं सम्पूर्णम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकर्म विरोधकः लोहितो लोहिताक्षश्च सामगानं कृपाकरः धरात्मा जः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसम्प्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्य ते पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्माशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्रामृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराधर भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभि द्वादशभिः श्लोकैः स्तोति च धरासुतं महत्तीं श्रियमाप्नोति हापरोधन्दो युवा। इति श्रीऋणमोचकः मङ्गलस्तोत्रं सम्पूर्णम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकर्म विरोधकः लोहितो लोहिताक्षश्च सामगानं कृपाकरः धरात्मा जः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसम्प्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्य ते पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्माशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्रामृत्यवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराधर भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिः द्वादशभिः श्लोकैः स्तोति च धरासुतं महत्तीं श्रियमाप्नोति हापरोधन्दो युवा। इति श्रीऋणमोचकः मङ्गलस्तोत्रं सम्पूर्णं। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानं कृपाकरः। धरात्मा जः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसम्प्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्य ते पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्माशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्रामृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराधर भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिः द्वादशभिः श्लोकैः स्तोति च धरासुतं महत्तीं श्रियमाप्नोति हापरोधन्दो युवा। इति श्रीऋणमोचकः मङ्गलस्तोत्रं सम्पूर्णं। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानं कृपाकरः। धरात्मा जः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसम्प्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्य ते पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्माशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्रामृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराधर भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिः द्वादशभिः श्लोकैः स्तोति च धरासुतं महत्तीं श्रियमाप्नोति हापरोधन्दो युवा। इति श्रीऋणमोचकः मङ्गलस्तोत्रं सम्पूर्णं। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानं कृपाकरः। धरात्मा जः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव। सर्वरोगापहारकः। वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसम्प्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्य ते पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्माशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्रामृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराधर भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभि द्वादशभिः श्लोकैः स्तोति च धरासुतं महत्तीं श्रियमाप्नोति हापरोधन्दो युवा। इति श्रीऋणमोचकः मङ्गलस्तोत्रं सम्पूर्णम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानं कृपाकरः। धरात्मा जः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसम्प्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्य ते पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्माशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्रामृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराधर भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभि द्वादशभिः श्लोकैः स्तोति च धरासुतं महत्तीं श्रियमाप्नोति हापरोधन्दो युवा। इति श्रीऋणमोचकः मङ्गलस्तोत्रं सम्पूर्णम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानं कृपाकरः। धरात्मा जः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसम्प्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्य ते पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्माशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्रामृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराधर भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिः द्वादशभिः श्लोकैः स्तौति च धरासुतं महत्तीं श्रियमाप्नोति हापरोधन्दो युवा। इति श्रीऋणमोचकः मङ्गलस्तोत्रं सम्पूर्णम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानं कृपाकरः धरात्माजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसम्प्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्य ते पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्माशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्रामृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराधर भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षित तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलं पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिः द्वादशभिः श्लोकैः स्तौति च धरासुतं महत्तीं श्रियमाप्नोति हापरोधन्दो युवा। इति श्रीऋणमोचकः मङ्गलस्तोत्रं सम्पूर्णम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानं कृपाकरः धरात्माजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसम्प्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्य ते पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्माशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्रामृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराधर भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षित तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलं पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिः द्वादशभिः श्लोकैः स्तौति च धरासुतं महत्तीं श्रियमाप्नोति हापरोधन्दो युवा। इति श्रीऋणमोचकः मङ्गलस्तोत्रं सम्पूर्णम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानं कृपाकरः धरात्माजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसम्प्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्य ते पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्माशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्रामृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराधर भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एवि द्वादशभिः श्लोकैः स्तोति च धरासुतं महत्तीं श्रियमाप्नोति हापरोधन्दो युवा। इति श्रीऋणमोचकः मङ्गलस्तोत्रं सम्पूर्णम्।